संख्येयो प्रमेयात्मा विशिष्य शिष्टकृच्युतिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः श्रीविष्णुप्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृताशुद्धवो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मापराक्रमः भूतभव्यभवन्नाथः पवनं पावनो नलः कामः कामकृत्कान्तः कामकामप्रदः प्रभुः युगादियुगाबद्धो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् विष्णो विशिष्टः शिष्टेष्टः शिखण्डीनंशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वभावो महीधरः